अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च नतोऽस्मि योगेन चित्तस्य पदेन वाचां बलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। वृत्तौ भाष्ये तथा धातुनाम पारायणादिषु विप्रकीर्णस्य तन्त्रस्य क्रियते सारसङ्ग्रहः। इष्टिपसङ्ख्यानवति शुद्धगण विवृतगूढसूत्रार्थ व्युत्पन्नरूपसिद्धिः वृत्तिरयं काशिका नाम। व्याकरणस्य शरीरं परिनिष्ठितशास्त्रकृत्यमेतावत् इष्टः परिकरबन्धः क्रियते अस्य ग्रन्थकारेण। अस्तु, वृद्धिरादेचिति सूत्रम् उपसङ्क्रान्तम्। तत्र अस्य सूत्रस्य कः अर्थः इति चेत् संज्ञासूत्रमिदम्। अत्र आकार इकार औकाराणां वृद्धिः इति संज्ञा क्रियते इति सूत्रार्थः वर्णितः। तत्र वृद्धिरादेचिति सूत्रं संज्ञासूत्रमेव कथम् इति कथं निर्णीयते इत्यादि विषयकं तत्र चर्चा इत्यादिकविषयिका चर्चा तत्र प्रवृत्ता आसीत्। एतत् सर्वं समाप्य इदानीं वृद्धिः इति यायं संज्ञा विधीयते सा संज्ञा तद्भावितानां वा अतद्भावितानां वा इति चेत् सामान्येन तद्भावितानाम् अतद्भावितानां च इत्युक्तम्। इदानीं तदुपरि चर्चाः चर्चिताः भवन्ति। पश्यामः। दृश्यते वा? आम् दृश्यते वा? इयं संज्ञा केवलस्य वा अवा प्रत्येकं वर्णानाम् आ ऐ औ इति एकैकस्य वर्णस्य वृद्धिसंज्ञा भवति वा समुदायस्य वा इति चेत् एकैकस्य। आ इत्यस्यापि वृद्धिसंज्ञा अस्ति, ऐ इत्यस्यापि वृद्धिसंज्ञा अस्ति, औकारस्यापि च वृद्धिसंज्ञा अस्ति इति उक्तम् एतावत्पर्यन्तम्। इदानीं योऽयं वृद्धिरादैच् इत्यत्र वृद्धिः आत् ऐच् इत्यत्र तकारः श्रूयते। तत् तपरकरणं किमर्थं कृतम् इति प्रश्नः पृच्छते पृच्छकेन। तकारस्य उच्चारणं किमर्थं करोति, तपरकरणं किमर्थं करोति? अधीतं पूर्वम् अस्माभिः। किमर्थम् आत् अत् इत् इत्यादि तपरकरणं किमर्थं करोति शास्त्रकारः? कोऽपि जानाति वा? केवलं दीर्घ आकारस्य एव ग्रहणार्थं। तपरकरणं किमर्थं करोति? तपरः तत्कालस्य इति सूत्रस्य सञ्चारार्थं खलु। तपरः तत्कालस्य तपरस्तत्कालस्य इति सूत्रस्य सञ्चारः यथा स्यात् इत्येवम् अर्थं किं करोति सूत्रकारः? तपरकरणं करोति। अत् इत्युक्ते केवलः एकमात्राकालिकः अकारः गृह्णीयात्। नो चेत् किं भवति? नो चेत् किं भवति? यदि तपरकरणं नास्ति चेत् अष्टादश सवर्णानां ग्रहणं। केन सूत्रेण सवर्णानां सर्वेषां ग्रहणं भवति? सवर्णस्य च प्रत्ययः। सत्यम्, अनुदित सवर्णस्य च प्रत्ययः इति सूत्रं वर्तते। तत् सूत्रं किं करोति? यत्र ये अण्वर्णाः उपदिष्टाः भवन्ति सूत्रेषु, ते अण्वर्णाः स्वसवर्णानपि गृह्णीयुः इति कृत्वा तेषां सवर्णानामपि ग्रहणं कारयति अनुदित सवर्णस्य च प्रत्ययः इति सूत्रम्। यत्र तेषां सर्वेषां सवर्णानां ग्रहणं न इष्टं, केवलस्य तत्कालिकानां सवर्णानां ग्रहणं यत्र इष्यते तत्र तपरकरणं करोति। तपरकरणं किमर्थमस्ति इदं सूत्रं? तपरस्तत्कालस्य इति नियमार्थम् अस्ति। यत्र तपरकरणं भवति तत्र तत्कालानामेव ग्रहणं यथा स्यात् अतत्कालानां ग्रहणं न स्यात् इत्येवमर्थं तपरः तत्कालस्य इति सूत्रम् अपेक्षितं खलु। इदानीं तपरस्तत्कालस्य इति एतत् सूत्रं कदा चरितार्थं भवति अथवा कदा वा तत् सूत्रं प्रवर्तते? यत्र अनुदित सवर्णस्य च प्रत्ययः इति सूत्रं प्रवर्तते तत्रैव अथवा तद्विषये एव तपरस्तत्कालस्य इति सूत्रमपि प्रवर्तते खलु।
नियमः कस्य भवति? यत्र विधिः अतिप्रसक्तो भवति अथवा अतिप्रसक्ता भवति विधिः, तत्र नियमनं भवति खलु? यत्र विधेः अतिप्रसंगित्वं भवति तत्र नियमनार्थं नियमसूत्रं प्रवर्तते खलु? एवं च यत्र यत्र नियमसूत्रं वर्तते तस्मात् पूर्वस्थानिकम् अथवा पूर्वभाविकं तावत् अथवा पूर्वकालिकं विधिसूत्रस्य अपेक्षा वर्तते। एवं वा? इदानीम् अनुदित सवर्णस्य च प्रत्ययः इति महोदय, नियम और इसमें थोड़ा सा इंग्लिश या हिंदी में बताएंगे प्लीज। जी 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 जी। जो नियम सूत्र है वो कहाँ प्रसक्त होते हैं? जहां पर विधि अधिप्रसंगित्व कर रहा हो। अधिप्रसंग मतलब जितना उसको चलना चाहिए था या हमें जितना विधि का अपेक्षा, विधि से अपेक्षा थी, उससे कुछ ज्यादा ही प्रसक्त हो जाए विधि सूत्र, तो हम वहां नियम करते हैं। बस विधि सूत्र का इतना ही स्थान हो, इससे ज्यादा इसका प्रवेश ना हो, है ना? नैरोइंग द स्कोप। हाँ, नैरोइंग द स्कोप। अधिप्रसंगित्वं यदस्ति विधि सूत्रस्य तस्य नियमनं क्रियते नियमसूत्रेण। आपने ये विषय सुना होगा कि अतिव्याप्ति अव्याप्ति। हाँ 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 सुना है ना आपने? ये हाँ ये हाँ बात। जी जी। अतिव्याप्ति मतलब क्या है? जितना उसको व्याप्त करना चाहिए था, जिस हाँ, विषय उसके को परे जितना जाए तो अतिव्याप्ति। हाँ। उसको अतिव्याप्ति कहते हैं। यानी उसका परे मतलब क्या है कि हमें इतना इष्ट है इस सूत्र का, ये इतना विषय हो, ये हमें इच्छा है कि अब ये सूत्र जो है इन विषयों पे संचरित हो, परंतु हम सूत्र का रचना में ऐसे कर देते हैं कि वो हमें जितना इष्ट है उससे भी कुछ ज्यादा ही प्रवेश कर देता है विषयों पे। तो हम वहां सूत्र को एक और सूत्र बनाते हैं, नियम सूत्र। हम कहते हैं कि बस इन विषयों पे नहीं होगा इस सूत्र का संचार। तो ये नियम सूत्र होता है। तो नियम वाक्य जो होता है, नियमन वाक्य जो बनता है सूत्र अथवा नियम सूत्र जिसको कहते हैं, उस नियम सूत्र से पूर्व भाव में आपको विधि सूत्र का संचार होना चाहिए। तभी हम लोग नियम विधि सूत्र बना सकते हैं, नियम सूत्र कर सकते हैं। हाँ हाँ हाँ। तो नियम सूत्र से पहले हमें अवश्य वहां पर विधि सूत्र का संचार होना चाहिए। अगर विषय प्राप्ति ही ना हो विधि सूत्र से, तो वहां नियम सूत्र होना अनुचित है ना? जी हाँ, जहां पर विषय ही नहीं है विधि सूत्र का, तो वहां नियम सूत्र चला जाए तो ये नियम सूत्र का भी अतिव्याप्ति होने लगे, तो उसका वो दोष है। अव्याप्ति। हाँ, अव्याप्ति नहीं, अव्याप्ति स्तरे अपि विधि सूत्र से यद अव्याप्तित्वम् अस्ति, हाँ, तेषु विषयेषु अपि यदि नियम सूत्र से संचारः चेत् भवति तर्हि तत् व्यर्थाय भवति अथवा दोषाय भवति। इदानीं पश्यन्तु, अनुदित सवर्णस्य च प्रत्ययः इति सूत्रं यत्र यत्र प्रवर्तते तत्र तत्र एव तपरस्तत्कालस्य इति सूत्रस्यापि प्रवृत्तिर्भवति। एवं वा? हाँ, विधिसूत्रस्य अनुदित सवर्णस्य च प्रत्ययः इति सूत्रस्य यत्र यत्र प्रवृत्तिर्भवति तत्र तत्र एव नियमसूत्रस्य तपरस्तत्कालस्य इति नियमसूत्रस्यापि प्रवृत्तिर्भवेत्। जिस विषय में विधि हो उसी विषय में नियम भी होना चाहिए। इदानीम् अण्वर्णाः ये भवन्ति ते सवर्णानां ग्राहकाः भवन्ति इति अनुदित सवर्णस्य इति सूत्रस्य अर्थः। के अण्वर्णाः? अण्वर्णाः के भवन्ति? अ इति आरभ्य लण् सूत्रस्थ लकारपर्यन्तम् अण्वर्णाः अनुदित सवर्णस्य परेण नकारेण इत्युक्तत्वात्। अकारादारभ्य अयुण् इति अकारादारभ्य लण् सूत्रस्थ लकारपर्यन्तं ये वर्णाः ते सर्वे अण्वर्णाः। एते एव वर्णाः, नाम
प्रत्याहारसूत्रे पठिताः एते एव वर्णाः अण्संज्ञकाः। ते यदा सूत्रे अपि पठिताः भवन्ति ते किं कुर्वन्ति, तत्र सूत्रे तेषां सवर्णानामपि ग्रहणं कारयन्ति। उदाहरणार्थम् अस्य च्वौ इति सूत्रं वर्तते। अस्य च्वौ इति सूत्रं वर्तते। च्वि प्रत्यये परतः अकारान्तस्य अङ्गस्य किं भवति, ईकारादेशो भवति इति सूत्रस्य अर्थः। च्वि च्वि प्रत्ययः कश्चित् अस्ति। उदाहरणार्थम् इदानीं दीर्घः नास्ति, दीर्घः जायते, दीर्घीकरोति, अफलीकरोति। अत्र दीर्घ इत्यत्र अकारः वर्तते, दीर्घ इत्यत्र अकारः वर्तते। अस्य त्वि इति प्रत्यये परतः अकारस्य किं भवति, ईकारादेशो भवति इति तत्र अकारः उच्चारितः, सः अकारः स्वसवर्णानपि ग्राहयति, सवर्णानपि गृह्णाति इति कारणेन किं भवति, अफलीकरोति इत्यत्रापि ईकारः भवति, मालीकरोति इत्यत्रापि ईकारः भवति खलु। यत् माला नासीत् तां मालां करोति, अमालां मालां करोति इति मालीकरोति। इदानीं माला इति आकारः कथं गृह्णाति, आकारः कथम् ईकारं वहति इति चेत् अस्य च्वौ इत्यत्र अण्वर्णः पठितः, सः अण्वर्णः स्वसवर्णान् गृह्णाति खलु। अस्य अ इति अकारम् उच्चार्य तस्य षष्ठी विभक्तिः अस्य इत्युक्तम्। अ इति प्रातिपदिकं, तस्य षष्ठी विभक्तिः अस्य, तस्य किं भवति, अकारस्य स्थाने अथवा अवर्णस्य अवर्णन्तस्य अङ्गस्य ईकारादेशो भवति च्वौ परतः इति। अण्वर्णः पठितः, सः अण्वर्णः स्वसवर्णान् दीर्घादीन् अपि गृह्णाति इति कारणेन मालीकरोति इत्यत्रापि ईकारः सिद्ध्यति। अवगतं वा? यत्र नेष्यते एवं, यत्र सर्वेषाम् अष्टादशानां वा अथवा 24 वा इति भेदाः सन्ति खलु। एकारस्य ह्रस्वाभावात् 18 भेदाः न भवन्ति, तत्र 12 एव। अथवा ऋ इति वर्णस्य कति भवन्ति, 24 ऋ इत्यस्य 18 plus 18 32 18 नास्ति तत्र। ऋ इति वर्णस्य 12 वर्णस्य दीर्घापि अस्ति, दीर्घः अस्ति, लृ वर्णस्य केवलं 12। एवं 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 30 भवति, 30 सत्यम्। एवं च एतेषामेव सर्वेषां ग्रहणं भवति इति इदं भवति। तत्र यत्र नेष्यते, सर्वेषां सवर्णानां ग्रहणं यत्र नेष्यते तत्र किं करोति सूत्रकारः, तपरस्तत्कालस्य इति वदति। अत्र केवलस्य ह्रस्वस्यैव ग्रहणं यथा स्यात्। तत्र तपरकरणं कस्य भवति इति चेत् ह्रस्वस्यैव भवति तपरकरणं। कुतः, तेषामेव अण् इति संज्ञा। अ इ उ ऋ लृ ए औ ऐ औ हय वर ल इति एते ये वर्णाः उच्चारिताः प्रत्याहारसूत्रे, एतेषामेव अण् इति संज्ञा वर्तते। ते स्वसवर्णान् गृह्णाति इति कृत्वा तेषां सवर्णानाम् अण्संज्ञायां प्राप्तायां अथवा अण्संज्ञापूर्वकं तेषां ग्रहणं यदा भवति तत्र वारयति नियमेन। अत्र केवलं ह्रस्वस्यैव दीर्घाणां नास्तु इति। दीर्घादीनां दीर्घस्य प्लुतस्य च ग्रहणं मास्तु इति कृत्वा तप्रकरणं तत्र भवति। इत्युक्ते यत्र अण्संज्ञा वर्तते अथवा येषाम् अण्संज्ञा वर्तते तेषामेव नियमनेन अतत्कालिकानां वारणं भवति। इदानीम् आकारः पठितः अत्र, वृद्धिः आदैच् इति खलु। वृद्धिः आदैच् इति। अयम् आकारः अण्संज्ञकः अस्ति वा?
मन्ये अस्ति नास्ति। कुतः? यदि अस्मात् पूर्वम् अकारः पठितश्चेत् सः आकारः आकारं गृह्णाति इति कृत्वा तस्य अण्संज्ञा स्यात्। साक्षात् आकारः अण्संज्ञकः नास्ति। बता देते, हिंदी में बता देते। सुविधा होगी। what, because it is included in that, that's why it is harasu. हाँ नहीं, वो क्या है, जो आकार है वो अण्संज्ञक है, उसके सारे दीर्घ आदि प्रभेद जो हैं वो अण्संज्ञा द्वारा जिस वर्ण को अण्ण ये संज्ञा दी है हमने, उसको सवर्णान गृह्णाति इस वचन से वो सारे अण्संज्ञक है, साक्षात अण्संज्ञक नहीं है, है ना। अण्ण वर्ण जो पठित है अ ई उण ऐसे, तो ये अण्ण वर्ण जो है यही अण्ण वर्ण है। जो हम दीर्घों को जो हम अण्संज्ञा कह रहे हैं या अच संज्ञा कहते हैं, वो क्या किससे मिल रहा है? वो अच संज्ञा या वो अनुदित सवर्णस्य चा प्रत्ययः इस सूत्र के बल से उन सबको भी हम अण्ण ये संज्ञा दे रहे हैं शास्त्र वाक्य से। वो साक्षात अण्ण संज्ञा के भाजन नहीं है। करेक्ट है ना, अवगतम। वो परंपरा से वो अण्संज्ञक है, न तो साक्षात। तो यहाँ भी आपने अगर वृद्धि ही अ ऐसे कहते तो अकार और उसके सारे प्रभेद उन सबको भी वृद्धि संज्ञा ये मिलती। करेक्ट। परंतु यहाँ आकार का उच्चारण किया है, आकार तो वैसे अण्ण है ही नहीं। स्वभाव से उसका अण्ण संज्ञा नहीं है। अगर इससे पूर्व अकार पढ़ा होता तो वो आकार अण्ण संज्ञक होने के कारण इस आकार को भी अण्ण संज्ञा दे सकता था, ग्रहण कर सकता था। परंतु यहाँ ऐसा नहीं है। अत्र किमस्ति, साक्षात् आकारः पठितः, आकारः अण्संज्ञकः नास्ति। अण्संज्ञकाभावात् इदानीम् अयम् आकारः स्वसवर्णान् अतत्कालिकान् अपि ग्रहणं कारयति वा? न कारयति। न कारयति। यदि अनुदित सवर्णस्य च प्रत्ययः इति सूत्रस्य सञ्चारः एव नास्ति, कुतः अण्त्वाभावात् आकारः अण् नास्ति इति कारणेन आकारः यदि अणेव नास्ति तर्हि अनुदित सवर्णस्य च प्रत्ययः इति सूत्रस्य सञ्चारः एव न भवति। यदि विधिसूत्रस्य सञ्चारः एव नास्ति तर्हि तपरस्तत्कालस्य इति सञ्चरति वा? अत्र न सञ्चरति। नियमसूत्रम् अस्ति। एवं च नियमसूत्रः तदा एव प्रवर्तते यदा विधिसूत्रं प्रवर्तते। अत्र विधिसूत्रस्य एव सञ्चाराभावः, अतः तपरस्तत्कालस्य इति सूत्रमपि अत्र न चलति, न आयाति, अत्र प्रवृत्तिं न प्रवर्तते। यदि तपरस्तत्कालस्य इति सूत्रं नैव प्रवर्तते तर्हि किमर्थम् आत् इति तपरं करोति इति प्रश्नः। वृद्धिः आत् ऐच् इत्यत्र, वृद्धिः आत् ऐच् इत्यत्र तकारं किमर्थं करोति इति पृष्टुः आशयः। कः? तकारस्य उच्चारणं तपरकरणं, तश्चासौ परश्च इति तपरः, तपरस्य करणम् उच्चारणं, तपरोच्चारणं, पररूपस्य तकारस्य उच्चारणं तपरकरणम् इति शब्दस्य अर्थः। तश्चासौ परश्च इति तपरः, तकारश्च असौ परश्च इति तपरः, तपरस्य करणम् उच्चारणं, कृ इति धातोः उच्चारणम् अर्थः अत्र। पररूपस्य तकारस्य उच्चारणं किमर्थं करोति, तपरकरणं किमर्थम् इति प्रश्नः। कुतः इति चेत् तपरस्तत्कालस्य इति सूत्रं तदा एव सञ्चरति यदि तत्र अनुदित सवर्णस्य इति सूत्रं सञ्चरेत्। अत्र आकारः अण्संज्ञकाभावात् आकारः अण्संज्ञकः नास्ति इति कारणेन अत्र विधिसूत्रस्य एव प्रवृत्तिर्नास्ति। किमर्थं नियमसूत्रं प्रवर्तेत? नियमसूत्रस्यापि प्रवृत्तिर्न भवति। इदानीं भीतिः कः इति चेत् अत्र आकारस्य अनन्तरं तपरं नोच्चारयामः अथवा तकारं नोच्चारयामः तर्हि किं भवति? भयः कुत्र अस्ति? आकारः ह्रस्वमकारं गृह्णीयात्,
आकारः प्लुतम् आकारं गृह्णीयात् इति अयं भयः खलु, अयमेव भयः, भीतिः, इयं भीतिः वर्तते। यदि तपरकरणं नास्ति चेत् अण्त्वात् अन्यानपि गृह्णीयात् इति भीतिः। परन्तु वदति आकारः ह्रस्वः नाम दीर्घः आकारः अण्संज्ञकः नास्ति, अण्संज्ञकः नास्ति, अतः ह्रस्वं वा प्लुतं वा न गृह्णात्येव इति तपरकरणं नापेक्षितम् इति एका युक्तिः। अपरा युक्तिः एका वर्तते। समाधात अथवा प्रश्नः किमर्थं पृच्छते इति चेत् यदि आकारः उच्चार्यमाणः आकारः दीर्घः यदि ह्रस्वमपि गृह्णीयात् दीर्घमपि गृह्णीयात् तर्हि अकारमेव उच्चारयेत् खलु। यदि आकारः ह्रस्वमपि गृह्णाति प्लुतमपि गृह्णाति चेत् तर्हि अकारं ह्रस्वमकारं ह्रस्वमकारमेव उच्चारयेत् सूत्रकारः। तथा न करोति। दीर्घे दीर्घादपि दीर्घग्रहणेनापि यदि ह्रस्वस्य अकारस्य ग्रहणं भवति प्लुतस्य ग्रहणं भवति चेत् तर्हि लाघवात् ह्रस्वमेव उच्चारयेत्, तेनैव त्रयाणामपि सङ्ग्रहः भवति। किमर्थम् आ इति करोति? आकार उच्चारणबलात् आकार उच्चारणेन हेतुना तत्र ह्रस्वाणां नास्ति ग्रहणम् इति वक्तुमपि शक्यते। यदि तीनों का ग्रहण इष्ट होता तो जो ह्रस्व आकार था उसी को उच्चारण कर लेते। आचार्य जो हैं वो दूसरे प्रयत्न करके थोड़ा सा दीर्घ का उच्चारण कर रहे हैं। दीर्घ उच्चारण के बल से, दीर्घ उच्चारण के कारण मात्र से हमें ये पता लगता है कि यहाँ आचार्य का ह्रस्व इष्ट नहीं है, है ना। तो आचार्यस्य दीर्घ उच्चारण सामर्थ्यादेव आकारस्य वचन सामर्थ्यादेव ह्रस्वानां ग्रहणं न भवति, प्लुतानां ग्रहणं स्यात् इत्येवमर्थं तपरकरणं कृतम् इति चेत् तन्निवारयति। तथा न अण्त्वाभावात् अयम् आकारः सर्वान् नोच्चारयेत्, अण्त्वाभावात् सवर्णान् न गृह्णाति, अतः सवर्णग्रहणाभावे तपरस्तत्कालस्य इत्यस्यापि सञ्चारः नास्ति इति। एतत् सर्वं कुत्र भवति? एतत् सर्वं सर्वे सर्वाः चर्चाः किमर्थं चर्चिताः भवन्ति इति चेत् तपरस्तत्कालस्य इति सूत्रमस्ति वा, तत्र तपरः तत्कालस्य इति द्विपदात्मकं सूत्रं। तपरः तत्कालस्य, तपरः इति एकं पदं, तत्कालस्य इति अपरं पदं। तपरः इति शब्दे कः समासः? दर्शनमात्रेण बहुव्रीहिः अवगम्यते। तः परः यस्मात्, परः यस्मात् सवर्णः तपरो भवति। इदानीम् उदाहरणार्थं पश्यामः। इत् इति वर्णः वर्तते, इत् इति पदम्, इत्। अत्र परः कः वर्णः? परवर्णः कः? तकारः। पूर्ववर्णः कः? पूर्ववर्णः इ। इदानीं तकारः परः अस्ति यस्य अथवा यस्मात् परः अस्ति सवर्णः तपरो भवति। इत्युक्ते इकारः तपरः इत्युच्यते। यस्मात् परः तकारः वर्तते सवर्णः तपरो भवति इति वदामश्चेत् बहुव्रीहि समासे अन्यपदार्थः भवति खलु। अन्यपदार्थः प्रधानं भवति बहुव्रीहि समासे। अन्यपदार्थे कः वर्णः आयाति इदानीम्? इत्यत्र तपरः कः? इकारः। सः परः यस्मात् परः तकारः वर्तते सः वर्णः इकारः तपरः इत्युच्यते। एतत् मनसि वर्तते अस्य। प्रष्टुः मनसि पृच्छकः किं मनसि निधाय इदं पृच्छते इति चेत्
तपरस्तत्कालस्य इत्यत्र बहुव्रीहिसमासः तः परो यस्मात् इति तपरः इति। अतः आकारः तपरः अत्र। आत् इत्यत्र कः तपरः? वृद्धिः आकारः तपरः। आकारः तपरः, तस्य आकारस्य तपरकरणस्य किमपि प्रयोजनं नास्ति, किमर्थं करोति इति पृच्छति। तत् स्पष्टीकर्तुम् इदानीं समाधानं वदति समाधाता। किमिति? तत्र तपरस्तत्कालस्य इति सूत्रे केवलः बहुव्रीहिसमासः न आश्रितः, अपि च तत्र पञ्चमी तत्पुरुषसमासोऽपि आश्रितः। तात् परः तपरः, तात् अपि परः तपरः इत्युक्ते तकारात् परः, तकारात् परः यः वर्णः भवति सः वर्णः अपि तपरो भवति। इदानीं वृद्धिः आत् ऐच् इति वर्तते। तकारः कुत्र अस्ति? आकारस्य अनन्तरं वर्तते तकारः। तात् परः इत्युक्ते तात् तकारात् परः, तकारस्य अनन्तरः कः? ऐच्, सोऽपि तपरः। तात् अपि परः तपरः। इदानीम् ऐच् वर्णः तपराः, ऐच् वर्णाः ये भवन्ति तेऽपि तपरसंज्ञकाः भवन्ति, तपराः भवन्ति। अस्य प्रयोजनमस्ति वा? हाँ, यतोहि ऐज् वर्णाः अण्संज्ञकाः, अण्संज्ञकास्ते तत्र अणुदित्सवर्णस्य च प्रत्ययः इति सूत्रेण तेषां सवर्णानां ग्रहणं भवति। तत्र तत्कालिकानामेव सवर्णानां ग्रहणं यथा स्यात् अतत्कालिकानां ग्रहणं न स्यात् इत्येवमर्थं तेषां तपरकरणं युज्यते। तत् कथं सिद्ध्यति? आद् इत्यत्र तकारेण युज्यति। आदित्यत्र तकारेण इदं सिद्ध्यति। कथं? तादपि तपरः, तादपि परः तपरः। तपरस्तत्कालस्य इत्यत्र बहुव्रीहिसमासः अपि आश्रितः एवं पञ्चमी तत्पुरुषसमासोऽपि आश्रितः। तः परो यस्मात् सोऽपि तपरः, तात् परः सोऽपि तपरः। उभयविधसमासस्य तत्र आश्रयणात् अत्र यद्यपि तकारस्य प्रयोजनम् आकारे नास्ति, किमपि आकारविषये तकारस्य किमपि प्रयोजनं नास्ति, परन्तु तस्य प्रयोजनम् ऐदर्थम्, ऐच् इति प्रत्याहारार्थं तपरकरणं कृतं। तत् कथम् इति पश्यामः। एतत् सर्वं तत्र मया सङ्ग्रहः कृतः। तपरकरणं किमर्थम्? तपरः तत्कालस्य इति तत्कालस्य ग्रहणं यथा स्यात् इत्येवमर्थं। तत्कालस्य ग्रहणं यथा स्यात्, अन्यकालस्य ग्रहणं न स्यात् इत्येवमर्थं तपरकरणं कृतम्। इत्युक्ते आकारः तत्कालिकस्य दीर्घकालिकस्य द्विमात्राकालिकस्य आकारस्य एव ग्रहणं यथा स्यात् एकमात्राकालिकस्य वा अथवा त्रिमात्राकालिकस्य आकारस्य ग्रहणं न स्यात् इत्येवमर्थम् इति। अणुदित् सवर्णस्य इति सवर्णग्रहणम् अण्वर्णानां नायम् आकारः अण्, अयम् आकारः अण् नास्ति। अणुदित् सवर्णस्य च प्रत्यय इति सूत्रम् इत्यत्र प्रवर्तते, तत्र एव तपरकरणस्य प्रयोजनं भवति। अण्वर्णे तत्र अण्वर्णानां मध्ये तत्सूत्रं प्रवर्तते, सवर्णग्राहकं सूत्रम्। इदम् अण्णेव नास्ति, किमर्थं तर्हि तपरकरणं कृतम्? एवं तर्हि आत् इति अन्यत्र कुत्रापि नास्ति, कुत्रापि नास्ति, एकमेव सूत्रे अस्ति। यत्र यत्र तपरकरणं भवति, नाम यत्र यत्र बहुव्रीहि अपेक्षितो भवति, बहुव्रीहिसमासः अपेक्षितो भवति, तत्र तत्र सर्वत्र तपरस्तत्कालस्य इति सूत्रस्य सञ्चारः यदि इष्यते तर्हि तत्र सर्वत्र तकारस्य ह्रस्वेन अकारेण सह प्रयोगं करोति। Oh, very good. I never noticed. Thank you very much. That's wonderful. एवमेव अस्ति। नो चेत् दीर्घमेव साक्षात् उच्चारयति, इ उ इत्येव उच्चारयति सूत्रकारः। Oh, beautiful.
इदानीम् ईदूदे द्विवचनं प्रगृह्यम् इत्यत्र ईत् ऊत् इति उच्यते खलु तर्हि इति शङ्का स्यात्। ईत् ऊत् इति तपरकरणमस्ति खलु इति चेत् तत्र ईकारः ऊकारः मध्ये अनयोर्मध्ये सन्धिः न स्यात् इत्येवमर्थं व्यवधायकं तत्र तकारकरणं न तु तत्र तपरकरणम्। ई उ ए इति एवम् अस्ति। नो चेत् तत्र यणादेशः स्यात् अथवा अयादेशः स्यात्। तद् वारणार्थं नाम अध्येता नाम यः जिज्ञासु वर्तते सः सूत्रम् अन्यथा न अर्थापयेत् इत्येवम् अर्थं तत्र व्यवधायकं तत्र व्यञ्जनानां समावेशः कृतः। एवम् अति सुन्दरम् अस्ति। एवं च तपरशब्दोऽयं बहुव्रीहिसमासः इति मनसि अस्ति, अतः एवं वदति। तत्र बहुव्रीहिसमासः तात् परः यस्मात् सोऽपि तपरः इति पञ्चमी तत्पुरुषः अपि तत्र आश्रियते। तेन आकारस्य कृते तपरकरणं नास्ति, परन्तु ऐदर्थमस्ति इति। तपरशब्दोऽयं बहुव्रीहिः, तथा च तः परो यस्मात् स तपरः इति आकारः तपरः। आकारस्तपरः परन्तु सः अणेव नास्ति। अण्त्वाभावात् सवर्णग्रहणं नास्ति तस्य। सवर्णग्रहणमेव नास्ति चेत् तर्हि तस्य तपरस्तत्कारस्य इति सूत्रस्य सञ्चारोऽपि न भवति। किमर्थं तपरकरणं करोति इति पुनः पृष्टा। तस्य समाधानं वदति। तपरशब्दोऽयम् अस्त्येव बहुव्रीहिः अस्त्यपि च पञ्चमी तत्पुरुषः। तपरस्तत्कालस्य इति सूत्रे तपरः इति पदे बहुव्रीहिसमासः अपि आश्रियते, एवमेव पञ्चमी तत्पुरुषसमासोऽपि। तादपि परः तपरः इति। एवं च नात्र तपरः आकारार्थः। आकारस्य कृते तपरकरणः तपरः नास्ति, तर्हि अपि तु एजर्थः। ऐजर्थः ऐच्। ऐकार औकारो अन्यकालिकसवर्णान् यथा न गृह्णीयाताम् इति। ऐकारः औकारः च अन्यकालिकान् सवर्णान् न गृह्णीयाताम् इत्येवमर्थम् अत्र आत् इत्यत्र तपरकरणं कृतम्। अवगतं वा? So here वृद्धि आ तैच् इति भवितुमर्हति। आ तैच् एवं तैच्। ओके। तकारस्य आकारे किमपि प्रयोजनं नास्ति। तकारः उत्तरार्थं वर्तते। पूर्वस्य अत्र अवर्णस्य पञ्चमी अस्ति वा आत्? न तथा नास्ति तथा नास्ति। तथा नास्ति। अस्तु अस्तु। एवं शङ्का स्यात्। साधु पृष्टम्। अत्र आत् इति पञ्चमी अकारस्य पञ्चमी अपि आत् इति भवति। अ इत्यस्य पञ्चमी आत् इति भवितुं शक्यते, परन्तु तथा अत्र विवक्षा नास्ति, व्याख्यानम्। इदानीं तद् वृत्तिं पश्यामः। वृत्तौ किम् उक्तमस्ति? तपरकरणम् ऐजर्थम् अस्ति वा तत्र वृत्तौ? तपरकरणम् ऐदर्थम्। ऐजर्थं कथं भवति? तादपि परः तपरः इति। तादपि परः तपरः इति तत्र पञ्चमी तत्पुरुषसमासः तत्र आश्रीयते इति ज्ञापनार्थम् अत्र आदैच् इत्यत्र तपरकरणम् एवं कृतम्। तपरस्तत्कालस्य इति सूत्रे केवलः बहुव्रीहिसमासः आश्रीयते इति न, तत्र पञ्चमी तत्पुरुषः अपि आश्रीयते। तस्य प्रयोजनं वृद्धिरादैच् इत्यत्र। येन किं साधितं भवति? ऐज्वर्णानां तपरकरणेन किं साधितं भवति इति चेत् खट्वैडकादिषु त्रिमात्र चतुर्मात्र प्रसंग निवर्तते। खट्वैडक अत्र किं किमस्ति? खट्वा प्लस् एडक। एडकः मेषः। खट्वा प्लस् एडक इति स्थितिः। खट्वा इत्यत्र आकारः दीर्घः अस्ति, द्विमात्राकालिकः। तस्य अनन्तरम् एडकः इत्यत्र एकारः सोऽपि द्विमात्राकालिकः दीर्घः। इदानीं दीर्घेण सह एकादेशः क्रियते। केन सूत्रेण? खट्वा प्लस् एडक आ ए। एवं स्थिते किं भवति अत्र? वृद्धिरेचि। वृद्धिरेचि इति सूत्रं प्रवर्तते। अवर्णाद् एचि परे वृद्धिः स्यात्। वृद्धिरेचि इति। इदानीम् आकारः दीर्घः द्विमात्राकालिकः,
एकारोपि दीर्घः अनयोर्मध्ये अनयोः स्थाने एकादेशः जायमानः सः किं स्यात् 2 + 2 4 चतुर्मात्राकालिकः आदेशः स्यात् चतुर्मात्राकालिकः नास्ति तर्हि त्रिमात्राकालिकोऽपि स्यात् किं त्रिमात्राकालिकस्य वृद्धिः इति संज्ञा अस्ति वा नास्ति नास्ति अत्र तपरकरणं यदि ऐदर्थं न स्यात् तर्हि ऐकारः अथवा औकारः प्लुतानामपि गृह्णीयात् तेन प्लुतस्यापि वृद्धिसंज्ञा दीर्घस्यापि च वृद्धिसंज्ञा ऐ इति दीर्घस्यापि वृद्धिसंज्ञा ऐ इति प्लुतस्यापि वृद्धिसंज्ञा स्यात् तेन दीर्घस्य च स्थाने उभयोः दीर्घयोः स्थाने एकादेशः जायमानः सः प्लुतः स्यात् कदाचित् तद्वारणार्थं तपरकरणं वृद्धिसंज्ञासूत्रे कृतं केवलः दीर्घः ऐकारः एव वृद्धिसंज्ञकः केवलः दीर्घः औकारः एव वृद्धिसंज्ञकः प्लुतः ऐकारः प्लुतः औकारः वृद्धिसंज्ञकः नास्ति तेन वृद्धिसंज्ञकः आदेशो भवति वृद्धिरेचि इत्यत्र दीर्घः एव भवति न तु प्लुतः अवगतं वा अवगतम् खट्वा एडक इत्यत्र द्विमात्रयोः जायमानः एकादेशः स कदाचित् प्लुतः अथवा कदाचित् चतुर्मात्राकालिकः स्यात् यदि अत्र तपरकरणम् ऐदर्थं नास्ति चेत् तर्हि एवं दोषः स्यात् तद्वारणार्थं तपरकरणम् ऐदर्थं कृतम् ऐकार औकारार्थं तपरकरणं कृतम् आकारस्य कृते अपेक्षा नास्ति ऐदर्थं तपरकरणं कृतम् अवगतं वा अवगतम् अस्तु इदानीम् उदाहरणानि पश्यामः वृद्धिरादेचितसूत्रस्य उदाहरणानि इदानीं किं किम् उक्तम् अयम् आकारः ऐकारः औकारश्च वृद्धिसंज्ञकाः भवन्ति इत्युक्तम् आ ऐ औ इति एते वर्णाः वृद्धिसंज्ञकाः तत्र ये तद्भाविताः अतद्भाविताः तेषां सामान्येन वृद्धिसंज्ञा भवति इति उक्तम् महोदय तद्भावित अतद्भावित पुनः एकवारं स्मारयतु तद्भावितः कः इति चेत् वृद्धिः इति संज्ञाम् उच्चार्य यत्र वृद्धिः क्रियते सः तद्भावितः उदाहरणार्थं खट्वैढकः इत्यत्र खट्वा एडक इति स्थिते ऐकार आदेशः वृद्धिर्भवति इति उक्त्वा ऐकारः आदिष्टोऽयं खलु खट्वा प्लस् एडक इति स्थिते ऐकारः कथम् आगतः अत्र ऐकारः वृद्धिः एचि एचि परे अवर्णाद् एचि परे वृद्धिर्भवति इति वृद्धिशब्दम् उच्चार्य अत्र ऐकारः आगतः ऐकारः तत्र निर्दिष्टः साक्षात् वृद्धिशब्दः अस्ति तत्र तद्भावित वृद्धिशब्दम् उच्चार्य ऐकारः भाव्यते चेत् तर्हि स ऐकारः स्वसंज्ञया भावितः अतः तद्भावितः यत्र साक्षात् अस्ति प्रकृत्या एव साक्षात् अस्ति उदाहरणार्थं माला शाला अत्र आकारः वर्तते अयम् आकारः सोऽपि वृद्धिसंज्ञकः परन्तु वृद्धिर्भवति इति कृत्वा तत्र आकारः नोपदिष्टः मकारानन्तरं वृद्धेः उच्चारणं कुर्यात् इति मा तदनन्तरं लकारः तस्मात् अनन्तरं पुनः वृद्धेरुच्चारणं कुर्यात् ला एवं नास्ति कुत्रापि माला इति शब्दः माला शब्दस्तावत् स्वाभाविकः आकारवान् वृद्धिसंज्ञावर्णवान् एवं च आश्वलायनः ऐतिकायनः इति उदाहरणं पश्यामः वृद्धिरादेचिति सूत्रस्य एतम् उदाहरणद्वयं दर्शितम् आश्वलायनः ऐतिकायनः कोऽयम् आश्वलायनः अश्वल इति पुरुषस्य अपत्यम् अश्वलस्य अपत्यम् आश्वलायनः इतिकस्य अपत्यम् ऐतिकायनः अश्वलस्य अपत्यम् इति आश्वलायनः इतिकस्य अपत्यम् ऐतिकायनः अपत्यम् इत्युक्ते पुत्रम्
पुत्रः सन्तान सन्ततिः सन्तति। इदानीम् अश्वलस्य अपत्यम् इति विग्रहवाक्यम् इति लौकिकं विग्रहवाक्यम्। अस्य शास्त्रीयं विग्रहवाक्यं किं भवति? अश्वल ङस् अपत्यं सु इति खलु? अश्वल ङस् अपत्यं सु इति एवम् अस्य विग्रहवाक्यं भवति, शास्त्रीयं विग्रहवाक्यं। लौकिकं विग्रहवाक्यम् अश्वलस्य अपत्यं षष्ठीविभक्तिः। लौकिकं विग्रहवाक्यम् अश्वलस्य अपत्यं, शास्त्रीयं विग्रहवाक्यम् अश्वल ङस् अपत्यं सु इति। अश्वल इति षष्ठीसमर्थ अश्वल इति षष्ठीसमर्थात् प्रातिपदिकात् अपत्यम् इत्यस्मिन् अर्थे नडादिभ्यः फक् इति सूत्रम्। इदानीम् अश्वलस्य अपत्यम् इति पदद्वयं वर्तते। विग्रहवाक्ये किमस्ति? विग्रहवाक्यं कथमस्ति? अश्वलस्य इति एकं पदम्, अपत्यम् इति द्वितीयं पदम्। अस्य तद्धितवृत्तौ किं भवति? फक् इति प्रत्ययः क्रियते। तद्धितवृत्तौ किं भवति? पदद्वयं विग्रहवाक्ये प्रदर्श्यते, परन्तु प्रत्ययस्तु तावत् एकस्मात् पदात् भवति खलु? तथा अस्ति वा सर्वत्र? अश्वलस्य अपत्यम् इति पदद्वयं विग्रहवाक्ये, तद्धितवृत्तौ सति प्रत्ययः कस्मात् भवति? एकस्मादेव, आश्वलायनः इत्येव भवति। आश्वलायनापत्यः इति नास्ति खलु? आश्वलायनापत्यः इति अथवा आश्वलापत्यकः अथवा एवं किमपि न भवति। कथं भवति? वृत्तौ यत् वाक्यं विग्रहवाक्यं भवति स एव अर्थः वृत्तेरनन्तरमपि स्यात्। उदाहरणार्थं राजपुरुषः, राजपुरुषः इत्यस्य विग्रहवाक्यं किम्? राज्ञः पुरुषः इति पदद्वयं विग्रहवाक्ये। समस्तपदे अपि किं भवति? पदद्वयं श्रूयते, राजपुरुष इति पदद्वयं श्रूयते तत्। यद्यपि इदम् एकं पदं, तथापि तन्मध्ये पदद्वयं विभागं कर्तुं शक्नुमः। यद् विग्रहवाक्ये आसीत् तदेव इदानीं समस्तपदे अपि वर्तते। परन्तु अत्र यद् विग्रहवाक्यं प्रदर्शितं तद्धितवृत्तौ अश्वलस्य अपत्यम् इत्यत्र पदद्वयं प्रदर्शितं, परन्तु प्रत्ययः किं भवति? एकस्मात् पदादेव भवति, एकस्मात् भवति, अश्वल इति पदात् भवति। अपत्यम् इति पदात् किमर्थं न भवति इत्युक्ते समर्थानां प्रथमाद्वा इति सूत्रं वर्तते। समर्थानां प्रथमात् विकल्पेन तत्र प्रत्ययः भवति। समर्थानां मध्ये समर्थाः के अत्र शब्दाः? अश्वलस्य इति समर्थं पदम्, अपत्यम् इत्यपि समर्थं पदम्, अर्थं वक्तुं समर्थः अस्ति। इदानीं पठत् घटत् इति शब्दाः सन्ति, परन्तु ते अनर्थकाः। अश्वलस्य इति सार्थकं पदम्। अत्र यत् व्यक्तवागपि अस्ति, अर्थस्य निरूपणे समर्थश्च भवति। सः सम्बद्धार्थः इत्यादि सर्वे तत्र अर्थाः तत्र वर्णिताः। समर्थ इति पदस्य को अर्थः इति चेत् सम्बद्धार्थः समर्थः, सङ्गतार्थः समर्थः इति एवं सर्वं तत्र वर्णितं वर्तते। एवं च समर्थानां मध्ये यत् प्रथमासमर्थं भवति तस्मात् किं भवति? प्रत्ययः भवति। उदाहरणं पश्यामः, अष्टाध्यायी वर्तते वा सर्वेषां पार्श्वे? तस्यापत्यम् इति सूत्रं पश्यन्तु। तस्यापत्यम् इति सूत्रं कुत्र अस्ति? तस्यापत्यं 4192। भवतु, साधु। कृपया अष्टाध्यायीं पश्यन्तु, पुस्तकमेव पश्यन्तु साक्षात्। तत्र दृष्टं वा, लब्धं वा सर्वेषां? चतुर्थाध्यायस्य प्रथमपादस्य 92तमं सूत्रम्। प्राप्तं महोदय। प्राप्तं वा? इदानीं तस्य अपत्यम् इति सूत्रम्। तस्य अपत्यं, तस्य इत्यस्य को अर्थः?
षष्ठी समर्थात् प्रातिपदिकात् इत्यर्थः। तस्य इत्युक्ते षष्ठी समर्थात् इत्यर्थः। अपत्यम् इत्यस्मिन् अर्थे। इतः ऊर्ध्वं यानि सूत्राणि वयं पश्यामः तत्र सर्वत्र षष्ठी समर्थः अपेक्षितः, षष्ठ्यन्तं पदं स्यात्। तदनन्तरम् अपत्यम् इत्यस्मिन् अर्थे उच्यमानाः प्रत्ययाः अथवा विधीयमानाः प्रत्ययाः ज्ञेयाः इति सूत्रस्य अर्थः। अत्र प्रथमोच्चारितं पदं किमत्र तस्यापत्यम् इत्यत्र अश्वलस्य न न न तस्यापत्यम् इति सूत्रे किमुच्चारितम् आदौ तस्य इति षष्ठ्यन्तं पदम् उच्चारितम् आदौ। अतः इदं षष्ठ्यन्तं पदं प्रथमोच्चारितम्। इदानीम् अपत्यम् अश्वलस्य इत्यपि वक्तुं शक्यते वा? अश्वलस्य अपत्यम् इदमपि साधु। एवमेव अयं अपत्यम् अश्वलस्य इत्यपि वक्तुं शक्यते। इदानीं प्रथमः कः इति चेत् कोऽपि नियमः नास्ति। अश्वलस्य इत्यपि वक्तुं शक्यते, अपत्यम् इत्यपि वक्तुं शक्यते। समर्थानां मध्ये यत् प्रथमोच्चारितं समर्थं तस्मादेव विकल्पेन प्रत्ययो भवति इति उच्यते। तत्र कुत्र प्रथमोच्चारितम् इति चेत् सूत्रे तु प्रथमोच्चारितं वर्तते, तत्पदं प्रथमासमर्थम्। अत्र सूत्रे किमस्ति? तस्य इति षष्ठ्यन्तं पदम् आदौ उच्चारितम्। अतः तस्मात् षष्ठीसमर्थात् एव पदात् प्रत्ययाः भवन्ति, न तु अपत्यमिति द्वितीयासमर्थात्। अवगतं वा? एवं च अश्वलस्य अपत्यम् इति विग्रहवाक्ये यद्यपि पदद्वयं दृश्यते, तथापि प्रथमासमर्थं तावत् षष्ठ्यन्तं पदं। कुतः? तस्यापत्यम् इति तस्य इति षष्ठ्यन्तस्य पदस्य आदौ उच्चारणात्। तस्मिन्नेव प्रकरणे नडादिभ्यः महोदय, समर्थानां प्रथमाद्वा इति अपि सूत्रमस्ति वा? समर्थानां प्रथमाद्वा इति तत्रैव अस्ति, तत्रैव पश्यन्तु। तत्रैव तद्धिताः यूनस्तिः अणयोरनार्षयोर्गुरुकोत्तमोत्तरे समर्थानां प्रथमाद्वा। इतः ऊर्ध्वं यत् अनुक्रमिष्यामः तद्धितप्रत्ययाः ते सर्वे प्रथमासमर्थात् भवन्ति, द्वितीयासमर्थात् न भवन्ति इत्यर्थः। So whatever in the sutra uttered first should be samartha, considered as samartha. Both are considered as samarthas, but that is the only shabda which will gain the pratyaya. Avagatam. So एवमस्ति। एवं च अश्वलस्य अपत्यम् इत्यत्र यद्यपि पदद्वयं तत्र प्रथमासमर्थं तावत् अश्वलस्य इति पदम्, अतः तस्मादेव प्रत्ययः भवति। अत्र अश्वलशब्दः कुत्र पठितः इति चेत् नडादिभ्यः फक् इति सूत्रे नडादिगणे पठितः। नडादिभ्यः फक् इति सूत्रं वर्तते, तत्र पश्यन्तु तस्मिन्नेव प्रकरणे नडादिभ्यः फक्। नडादिभ्यः प्रातिपदिकेभ्यः कीदृशेभ्यः? षष्ठीसमर्थेभ्यः प्रातिपदिकेभ्यः अपत्यम् इत्यस्मिन् अर्थे फक् इति प्रत्ययः भवति। अवगतं वा? इदानीं नडादिगणे अश्वलशब्दः पठितः अस्ति इति कारणेन अश्वलशब्दात् षष्ठीसमर्थात् ङस् प्रत्ययान्तात् अश्वलशब्दात् फक् इति प्रत्ययः भवति। टु मध्ये द्वितीयसङ्ख्या यत्र वर्तते अश्वल ङस् फक् इति स्थितिः, नडादिभ्यः फक्। तदनन्तरं किं भवति? तद्धितान्तं भवति वा? इदानीम् अश्वल ङस् फक् एतत् सर्वं तद्धितान्तमस्ति वा? तद्धितान्तस्य प्रातिपदिकम् इति संज्ञा अस्ति वा? कृत् तद्धित समासाश्च इति सूत्रात् तद्धितान्तस्य प्रातिपदिकम् इति संज्ञा अस्ति। एवं च अश्वल इति अकारादारभ्य फक् इति ककारपर्यन्तं सम्पूर्णस्य प्रातिपदिकम् इति संज्ञा अस्ति वा? इदानीं प्रातिपदिकस्य अवयवभूतः सुप्रत्ययः अस्ति वा? नस्। प्रातिपदिकस्य मध्ये
एतत् सर्वं प्रातिपदिकम् अकारादारभ्य फक् इति ककारपर्यन्तं प्रातिपदिकम् एतस्मिन् प्रातिपदिकस्य अवयवे अथवा प्रातिपदिकस्य अवयवभूतस्य सुप् ङ इत्यस्य किं भवति सुपो धातु प्रातिपदिकयोः इति लुक् भवति धातु अवयवस्य अथवा प्रातिपदिकावयवस्य सुपः लुक् भवति सुपः धातु प्रातिपदिकयोः इति धातु प्रातिपदिकयोः अवयवभूतस्य सुपः लुक् भवति इदानीं प्रातिपदिकावयवस्य ङस् इति सुपः लुक् भवति इति नष्टं भवति इदानीम् अश्वल फक् इति स्थितिः फक् इत्यस्य किम् अवशिष्यते फ प्लस् अ फ इति अकारान्तः प्रत्ययः अवशिष्यते अस्य फकारे परतः अथवा फ इति प्रत्यये परतः पूर्वस्य अङ्गम् इति संज्ञा अस्ति वा आम् यस्मात् प्रत्ययविधिस्तदेन प्रत्ययङ्गम् तदादि प्रत्ययङ्गम् यस्मात् प्रत्ययविधिः तदादि प्रत्ययङ्गम् अङ्गसंज्ञा विधानात् किं प्रयोजनम् अङ्गस्य इति अधिकारे प्रवेशः भवति अस्माकम् अङ्गस्य इति अधिकारसूत्रं तस्मिन् अधिकारे अस्माकं प्रवेशः इदानीं झट् इति जायते कुतः अङ्गसंज्ञा अस्ति इति कारणेन इदानीम् अश्वल इति शब्दस्य अङ्गसंज्ञा अस्ति इति कारणेन किं भवति सप्तमाध्यायस्य प्रथमपादस्य आदिमं सूत्रं द्वितीयं सूत्रं क्षम्यतां द्वितीयं सूत्रं पश्यन्तु किमस्ति सप्तमाध्यायस्य प्रथमपादस्य द्वितीयं सूत्रं 712 आयनेयीनीययः फड खच घाम प्रत्ययादीनाम् इति सूत्रं तत्र अङ्गस्य इति अनुवर्तते अङ्गस्य इति अनुवर्तते अङ्गस्य इति षष्ठी विभक्तिः वा अङ्गस्य स्थाने अङ्गस्य इतः यानि सूत्राणि विधीयन्ते तत्सर्वम् अङ्गस्य कार्यं कारयन्ति अथवा अङ्गस्य स्थाने भवन्ति इति इदानीं फ ढ ख झ घाम् इति वर्तते तत्र षष्ठ्यन्तं पदम् आयनेयीनीयः इति प्रथमबहुवचनम् एते आदेशाः भवन्ति केषां स्थाने फ ढ ख झ घाम् कीदृशानां प्रत्यय आदीनां फ ढ ख झ घाम् स्थाने किं भवति आयनादि आदेशाः भवन्ति तत्र फ इत्यस्य किं भवति आयन् इति आदेशः भवति प्रत्ययादेः फकारस्य प्रत्ययस्य आदौ विद्यमानस्य फकारस्य आयन् आदेशो भवति तेन अश्वल आयन् अ इति स्थितिः फकारोत्तरः अकारः तथा एव अस्ति केवलस्य फ इत्यस्य स्थाने आयन् इति आदेशः भवति अवगतं वा इति अश्वल शब्दात् अश्वल इति अङ्गादुत्तरस्य फकारस्य प्रत्ययस्य आदौ विद्यमानस्य फकारस्य आयनादेशः भवति अश्वल आयन् अ आयनादेशः एवं च अश्वल आयन् अ इति स्थितिः इदानीं फ इति प्रत्ययः वर्तते तत्र ककारः पूर्वम् आसीत् तस्य हलन्त्यम् इति सूत्रेण अस्माभिः इत्संज्ञा कृता वर्तते अतः फ इति प्रत्ययः इदानीं कित् प्रत्ययः सत्यं वा ओके फक् इस् कित् देयरफॉर आयन इस् आल्सो कित् हा तस्य स्थाने अथवा आयनः सोऽपि किदेव आयन इति अकारान्तः आयनः सोऽपि किदेव अस्ति इदानीं कित्परे वर्तते वा किति परतः अङ्गं वर्तते वा अङ्गं किमत्र अश्वल इति अङ्गम् अश्वल इति अङ्गं सः अथवा तद् अङ्गं कित्परकं वर्तते वा वर्तते किति परतः अङ्गं वर्तते किति च इति एकं सूत्रं वर्तते
सूत्रस्य द्वितीयपादस्य अन्तिमं सूत्रं पश्यन्तु। इति च किति च इति एकं सूत्रं पश्यन्तु। सप्तमाध्यायस्य द्वितीयपादस्य अन्तिमं सूत्रं लास्ट् 118. हा किति च इति सूत्रं। हा तत्र तस्मात् सूत्रात् पूर्वं मृजेर् वृद्धिः इत्यपि पठितं वर्तते, अस्ति वा? मृजेः वृद्धिः इति पठितं वर्तते। तस्मात् सूत्रात् वृद्धिः इति पदम् अनुवर्तते। तदनन्तरं तद्धितेषु अचामादेः इत्यपि सूत्रं वर्तते, अस्ति वा? किति च इत्यस्य सूत्रस्य पूर्वतनं सूत्रं तद्धितेषु अचामादेः। तद्धितेषु इत्यस्य को अर्थः? तद्धितेषु परतः इत्यर्थः। अचाम् आदेः इत्युक्ते अचां मध्ये यः आदिः अच् तस्य इत्यर्थः। तद्धितेषु अचाम आदेशः कौन सा सूत्र है? 117. 117. ओके, थैंक यू। तत्रैव अस्ति। तद्धितेषु परतः अचाम् आदेः अचः स्थाने कीदृशेषु तद्धितेषु? किति तद्धितेषु। किति इति तस्य विशेषणं। कित् संज्ञक जो तद्धित हैं उसके परे रहते जो अंग है उनके उस अंग के जो अच हैं उन अचों में जो आदि अच है उसको वृद्धि। अचामादेः अचः स्थाने वृद्धिर्भवति कदा? तद्धितेषु परतः। कीदृशेषु तद्धितेषु परतः? किति तद्धितेषु। कित्परकेषु तद्धितेषु परतः किं भवति? अचामादेः अचः स्थाने वृद्धिर्भवति। इदानीम् अश्वल इत्यत्र कति अचः सन्ति? यत्र त्रयः। अ श्व इत्यत्र अकारः पुनः द्वितीयः, ल इत्यत्र च अकारः। अ श्व ल इत्यत्र त्रयः अकाराः सन्ति। त्रयाणां मध्ये आदिमः कः? आदौ विद्यमानः अकारः। तस्य स्थाने किं भवति? वृद्धिर्भवति। आश्वल आयन इति स्थितिः। आश्वल आयन आन्तरतम्यात् आकारः भवति। तदनन्तरं तत्र टङ्कने क्लेशः जातः। तदनन्तरं किं भवति? यस्येति च इति सूत्रं सञ्चरति। यस्येति च इति सूत्रम्। इदानीम् आयन इति शब्दस्य आयन इति प्रत्यये परतः पूर्वस्य भ इति संज्ञा अस्ति वा? भसंज्ञा भवति वा? आश्वल शब्दस्य भसंज्ञा अस्ति वा? भसंज्ञा केन सूत्रेण भवति? यचिभम्। यचिभम्। यचिभम् इत्यस्य को अर्थः? तो केवल यकारादि और अजादि नहीं अपितु तत्र सर्वनामस्थान भिन्न। असर्वनामस्थाने इति वर्तते तत्र। सर्वनामस्थान भिन्नाः ये यकारादि प्रत्ययाः अजादि प्रत्ययाः स्वादयः। भवतां पार्श्वे अष्टाध्यायी एव अस्ति खलु? पश्यन्तु। चतुर्थाध्यायस्य प्रथमपादं पश्यन्तु। चतुर्थाध्यायस्य प्रथमं पादं सु औजस् अम्मोक्ष्यस् इति सूत्रं। ज्ञाप्रातिपदिकात् सोजसमोक्ति अस्ति वा? लब्धं वा? आं महोदय। तत्र सु औजस् अम् औट् इति एतं विहाय एतान् प्रत्ययान् विहाय ततः आरभ्य अम्मोक्ष्यस् प्रत्ययात् आरभ्य पंचमाध्यायस्य चतुर्थपादस्य कप् प्रत्ययपर्यन्तं समाप्तिपर्यन्तं टिल द एंड ऑफ पंचमाध्याय। चतुर्थाध्यायस्य प्रथमपादस्य आदिम पंचप्रत्ययान् वर्जयित्वा पंचमाध्याय समाप्तिपर्यन्तं ये प्रत्ययाः विधीयन्ते तेषु यः अकारादि अथवा अजादि प्रत्ययाः यकारादि प्रत्ययश्च ते सर्वे अपि तस्मिन् परतः तेषु परतः पूर्वस्य भम् इति संज्ञा भवति। यचि भम्
शस् प्रत्ययादारभ्य कप प्रत्यय पर्यंतम स्वादयः, इन सबको हम स्वादि कहते हैं। सु आदि प्रत्यय, इनमें से जो सर्वनाम स्थान है उसको छोड़कर, सु औजस अम औट, इतने तो सर्वनाम स्थान संज्ञक है, तो उनमें सर्वनाम स्थान को छोड़कर जितने भी स्वादि प्रत्यय हैं उनमें जो यकारादि और अजादि प्रत्यय हों उन सबके परे रहते पूर्व की भ संज्ञा होती। एवं वा? इदानीम् आयन इति प्रत्ययः अजादिरस्ति वा? अजादिरस्ति। फक् इति प्रत्ययः आदिष्टः, अयं फक् प्रत्ययः कुत्र अस्ति? स्वादिषु अस्ति वा? चतुर्थाध्याय में तो चतुर्थाध्याय मध्ये एव पठितः खलु अयं प्रत्ययः नडादिभ्यः फक्। अतः स्वादिः, स्वादिरपि वर्तते अजादिरपि वर्तते, अतः तस्मिन् परे पूर्वस्य भ इति संज्ञा भवति वा? इति भम्, पूर्वस्य भसंज्ञा भवति। भसंज्ञायां सत्यं किं भवति? यस्येति च, यस्येति च इति सूत्रम्। यस्येति च किं वदति? अवर्णान्तस्य इवर्णान्तस्य च भसंज्ञकस्य अङ्गस्य लोपः भवति। आश्वल इति लकारोत्तरः अकारः वर्तते, तस्य अवर्णान्तस्य भसंज्ञकस्य अङ्गस्य लोपः भवति। ल इत्यत्र अकारः लुप्यते। आश्वल आयन, आश्वलायनः। अवगतं वा? आश्वलायनः। एवमेव इतिक शब्दात् ऐतिकायनः, इतिक शब्दः वर्तते, इतिक इति शब्दात् ऐतिकायनः, इकारस्य वृद्धिर्भवति, ऐ इति जायते, ऐतिक आयन ऐतिकायन। अवगतं वा? So bha saudhnya is bit not clear. भ संज्ञा, भ संज्ञा किमस्ति? स्वादि प्रत्ययाः के प्रत्ययाः स्वादजः सु इति आरभ्य पंचमाध्यायस्य समाप्तिपर्यन्तं ये प्रत्ययाः विधीयन्ते ते सर्वेपि प्रत्ययाः स्वादि प्रत्ययाः। ओके ओके ओके। 4:1 से लेकर 5:4 तक जितने भी प्रत्यय विहित हैं वो सारे स्वादि प्रत्यय कहलाते हैं। चतुर्थाध्याय के पहले पाद के सु ओजस का जो सु है वहां से लेकर कप, ये अंतिम प्रत्यय है पंचमाध्याय के। तो उस कप प्रत्यय पर्यंत जितने भी प्रत्यय पढ़े गए हैं वो सारे प्रत्ययों को हम स्वादि कहते हैं। उन स्वादियों में जो पहला 5 है उसको सर्वनाम स्थान कहते हैं। सु औजस अम औट, है ना? सुडनपुंसकस्य सूत्र से उसकी उन प्रत्ययों की हमें सर्वनाम स्थान ये संज्ञा दी गई। तो सु औजस अम औट इनको छोड़कर जितने भी स्वादी हैं, यानी चतुर्थाध्याय के सारे प्रत्यय, पंचमाध्याय के सारे प्रत्यय, उनमें जो अजादी प्रत्यय हैं, कुछ अजादी नहीं है, कुछ अजादी भी हैं, जो अजादी प्रत्यय हैं और जो यकार आदि प्रत्यय हैं, जैसे गर्गादिभ्यो यहीं एक प्रत्यय है तो यकार आदि प्रत्यय है। तो यकार आदि अथवा अजादी प्रत्यय उनके परे रहते पूर्व जो पद होगा जिससे ये प्रत्यय का, जिस प्रकृति से जो प्रत्यय हमने निष्पन्न किया है उस प्रकृति को हम भ ये संज्ञा देते हैं। तो एवं सो यहाँ पे अश्वल इस शब्द की भ संज्ञा हुई, भा संज्ञा होगी। तो भ संज्ञा होने से क्या लाभ? भ संज्ञा होने से यस्येति च इस सूत्र का संचार होगा। वो क्या कहते हैं? अवर्णान्तस्य इवर्णान्तस्य च भ संज्ञकस्य अंगस्य लोपः भवति। अवर्णान्तः अस्ति वा अयम्? अश्वल अथवा आश्वल। यस। अवर्णान्तस्य भ संज्ञा अस्ति वा इदानीम्? आयन शब्दे परे आयन परे आकारः अस्ति, अजादिप्रत्ययः। स्वादिरपि वर्तते, स्वादिः सर्वनामस्थान भिन्नः अजादिश्च।
आयनः तस्मिन् परे अथवा आश्वल शब्दस्य भसंज्ञा अस्ति। अयं भसंज्ञकः आश्वल शब्दः किमस्ति अकारान्तस्य वर्तते अवर्णान्तस्य तस्य लोपः भवति अवर्णान्तस्य अलोन्त्यस्य यस्येति च इति सूत्रेण भवति। यस्येति च इति सूत्रस्य अस्तु इति च इति सूत्रेण अकारस्य लोपः लकारोत्तरस्य अकारस्य लोपः भवति। किन्तु अत्र सवर्णे सवर्णे सवर्ण संधि कथं सवर्ण संधि से भी न सवर्ण संधि इत्यनेनापि इष्टसिद्धिर्भवति। परन्तु क्वचित् दोषः भवति यत्र सावर्ण्यं नास्ति अत्र अकारस्य आकारे परे सवर्ण अकस्सवर्णे दीर्घः इत्यनेनापि इष्टसिद्धिर्भवति। क्वचित् अजादिप्रत्ययः भवन्ति। अजादि इत्युक्ते अकारः एव भवेत् इति नियमः नास्ति खलु। उकारोऽपि स्यात् एकारोऽपि स्यात्। तेषु परे किमपि अन्यत् कार्यं प्राप्नुयात् तद् मा भूत् इति अकारस्य लोपः क्रियते। Hard to understand there, but yeah, there is other occasion because there it is akah savarne dirgha will work. वर्क् सत्यं सत्यम्। अत्र अकस्सवर्णे दीर्घ इत्यनेनापि इष्टसिद्धिर्भवति परन्तु अन्यत्र दोषाः सन्ति। अन्यत्र अस्य प्रयोजनं भवति लोपस्य अन्यत्र प्रयोजनमस्ति। Yes, thanks. अस्तु एवमेव औपगवः औपमन्यवः इति सूत्रम् इति उदाहरणद्वयं। शीघ्रं शीघ्रं समापयामः। कः समयः? अस्तु। औपगवः औपमन्यवः इति उपगोः अपत्यम् इति औपगवः उपमन्योः अपत्यम् औपमन्यवः इति। अवगतं वा? उपगु इति शब्दस्य इति शब्दात् अपत्यम् इत्यस्मिन् अर्थे किं भवति? बिदादिभ्यो ऐ इति सूत्रम्। अनृष्यानन्तर्ये बिदादिभ्यो ऐ इति सूत्रं वर्तते। उपगु उपगोः अपत्यम् इत्यस्मिन् उपगोरपत्यम् इत्यस्मिन् अर्थे उपगु शब्दात् अपत्यार्थे ऐ प्रत्ययो भवति। केन सूत्रेण? अनृष्यानन्तर्ये भिदादिभ्यो ऐ इति सूत्रम्। चतुर्थाध्याये प्रथमपादे एव अस्ति अपत्यप्रकरणं 7.1। तस्यापत्यं दृष्टं खलु भवद्भिः। तत्रैव तस्मिन्नेव प्रकरणे इदमपि सूत्रं पठितम् अनृष्यानन्तर्ये भिदादिभ्यो ऐ इति। 104 तत्र बिदादिगणेभ्यः नडादिभ्यः यथा फक् भवति बिदादिगणपठितेभ्यः प्रातिपदिकेभ्यः ऐ प्रत्ययो भवति। आश्वलायनः इत्यत्र नडादिगणपठितत्वात् फक् प्रत्ययः। एवमेव बिदादिगणे बिदा वैदाः बिदस्य अपत्यं वैदाः इति। तत्र बिदादिगणे पठिताः शब्दाः सन्ति। ते शब्दाः केचन ऋषिवाचकाः केचन अनृषिवाचकाः। बिदादि इति एकः गणः तत्र बहवः शब्दाः पठिताः। तेषु शब्देषु केचन शब्दाः ऋषिवाचकाः केचन अनृषिवाचकाः। तेषु ये अनृषिवाचकाः ये सन्ति तेभ्यः अनन्तरापत्ये प्रत्ययः भवति। अनृष्या अनन्तर्ये ये अनृषिवाचकाः भवन्ति ये ऋषिवाचकाः न सन्ति तेषां कस्मिन् अपत्ये इति चेत् अनन्तरापत्ये। अत्र अनन्तरापत्यं गोत्रापत्यं युवापत्यम् इति भागः क्रियते। अनन्तरापत्यः कः? अनन्तरापत्यं कस्य भवति? अनन्तरापत्यम् इति कस्य नाम इति चेत् साक्षात् फस्ट् जनरेशन् फस्ट् सन्ततिः सः अनन्तरापत्यः। द्वितीयः सेकेंड जनरेशन किं भवति? गोत्रापत्यकः भवति। हाँ, तीसरी जो पीढ़ी होगी तो उसकी युवापत्य। हाँ, तो एवं तत्र पुत्रः पौत्रः तस्य अनन्तरं ये सन्ति प्रपौत्रादयः। फर्स्ट जनरेशन इज व्हाट? अनन्तरापत्यम।
अनन्तरापत्यं प्रथमपुत्रः पुत्रस्य नाम अनन्तरापत्यं तदनन्तरं पौत्रः भवति सः गोत्रापत्यको भवति ओके प्रपौत्रः भवति इदानीं मूलपुरुषः एकः वर्तते तस्य पुत्रः अनन्तरापत्यं तस्य अनन्तरं सः युवापत्यः पौत्रः युवापत्यः अथवा गोत्रापत्यं गोत्रापत्यस्य अनन्तरमपि पुनः फस्ट् पुत्रः तदनन्तरं पौत्रः प्रपौत्रः एवं क्रमः खलु पुत्रः पौत्रः प्रपौत्रः एवं क्रमः so if Dasharatha is there Anantarapatyam is Rama then Dasharati okay तदनन्तरं रामस्य पुत्रः लवः तस्य नाम किं भवति गोत्रापत्यम् इत्यस्मिन् अर्थे भवति दशरथस्य गोत्रापत्यं लवस्यापि पुत्रः वर्तते लवस्यापि कश्चन पुत्रः वर्तते then that will be युवापत्यं सः युवासंज्ञकः कदा भवति इति चेत् लवस्य अपत्यं यदा भवति तदा दशरथः सजीवः भवेत् यदि मूलपुरुष अगर जीवित हो तब पौत्र का भी पुत्र हो प्रपौत्र then Dasharatha will get the Saudhya of Yuvapatya is it so no Dasharatha should be alive so that the prapoutra will be named as Yuva no chet he will be called as Gotra okay जीवति तु वंशे युवा इति एवं क्रमः तो एवं च अश्वलः इति कुत्र अस्ति उपगु अनन्तरापत्यम् इत्यस्मिन् अर्थे यदि अनृषिवाचकाः सन्ति बिदादिगणपठितेषु मध्ये केचन शब्दाः ऋषिवाचकाः केचन शब्दाः अनृषिवाचकाः ये अनृषिवाचकाः उदाहरणार्थं ऋषिः भवति उपमन्युः इति एकः ऋषिः अच्छा अंडरस्टूड जो ऋषिः केचन शब्दाः ऋषिसंज्ञकाः ऋषिवाचकाः केचन न ऋषिवाचकाः अनृषिवाचकाः ये अनृषिवाचकाः शब्दाः सन्ति तेभ्यः अनन्तरापत्ये ऐ प्रत्ययः भवति ये ऋषिवाचकाः सन्ति तेषाम् अपत्यं केवलं गोत्रापत्यम् अनन्तरापत्यं सर्वस्मिन् अवगतं वा सामान्य जनस्य कृते गोत्रापत्यं ये ऋषिवाचकाः सन्ति तेभ्यः सर्वत्र भवति अनृषिवाचकाः यदि चेत् तर्हि तेभ्यः अनन्तरापत्यम् इत्यस्मिन्नेव अर्थे भवति अनृष्य अनन्तर्ये अनृषिवाचकात् अनन्तर्ये अपत्ये ऐ प्रत्ययः भवति अन्येभ्यः विदादिभ्यः अपत्यम् इति सामान्ये अर्थे अथवा गोत्रापत्य इत्यस्मिन् अर्थे भवति ऐ प्रत्ययः इदानीम् उपगु इति पदं वर्तते उपगु इति कस्यापि ऋषेः नाम नास्ति महोदय पुनः एकवारं if it is a ऋषिवाचक then it can be for any अनन्तरापत्यं गोत्रापत्यं युवापत्यं if it is not or vice versa no sorry क्षम्यतां सत्यम् उक्तम् if it is ऋषिवाचकं then it will be in अनन्तरापत्यं गोत्रापत्यं युवापत्यं okay if it is not ऋषिवाचक non ऋषिवाचक then it will only have in the artha of anantarapatya got that so both are told in the vidadigana now you have words in vidadigana which are both rishivachakaah anrishivachakaascha so ruchivachakaah api ay pratyay asti va anya pratyay asti ay ऐ प्रत्ययः भवति इदानीम् उपगु इति पदं वर्तते उपगु इति पदं ऋषिवाचकं नास्ति कस्यापि ऋषेः उपगु इति नाम नास्ति उपमन्यु इति अस्ति अग्रे उपमन्यु ऋषिः कश्चित् उपनिषदि वर्तते तस्य नाम उल्लेखः नामोल्लेखः उपनिषद् मध्ये कुत्रापि उपमन्यु ऋषिः इति कृतं स्यात् उपमन्यु ऋषिः कृतं स्यात् उपगु इति कश्चित् ऋषिः नास्ति तो उपगोः अनन्तरापत्यं
अनृषि आनन्तर्ये अनृष्यानन्तर्ये भिदादिभ्यः ऐ प्रत्ययो भवति। तु उपगु ङस् ऐ इति स्थितिः। समर्थानां प्रथमाद्वा ऐ प्रत्ययः विधीयते। तदनन्तरं ङस् इत्यस्य विभक्तेः लुक् क्रियते सुपो धातुपरादिपदिकयोः इति अस्ति वा? उपगु अ इति स्थितिः। ऐ प्रत्ययः इत् अकारः। उपगु अ इति स्थितिः। उपगु अ इति स्थिते पुनः तत्र किति च इति सूत्रं दृष्टं खलु अस्माभिः। कुत्र? सप्तमाध्यायस्य द्वितीये पादे चरमं सूत्रं। किं सूत्रं किं किति च किति च किति किति च च किति च दृष्टमेव। तत् पुनः पश्यन्तु। पुनः किति च इति सूत्रं पुनः पश्यन्तु। तस्मात् पूर्वं तद्धितेषु अचामादेः इति सूत्रं वर्तते। तद्धितेषु अचामादेः इति सूत्रं। तद्धितेषु अचामादेः किं वदति? तद्धितेषु परतः अचामादेः अचः स्थाने वृद्धिर्भवति इति। किं सर्वेषु तद्धितेषु परतः भवति वा? न। किमस्ति? अचोयिनिति इति सूत्रं वर्तते तत्रैव। अस्ति वा? अचोयिनिति इति। ईति णिति च तद्धिते। अथवा ङित् प्रत्ययः स्यात् अथवा णित् तद्धितः स्यात्। तदा किं भवति? तद्धितः यदि ङित् अथवा णित् भवति तदा तस्मिन् परतः अचामादेः अचः स्थाने वृद्धिर्भवति। इदानीम् ऐ प्रत्ययः ङित् अस्ति वा? सवर्गपञ्चमः ञकारः सः इत्संज्ञकः अस्ति हलन्त्यम् इति सूत्रेण। अथवा अतः अकारः ऐ प्रत्ययः ङित् अस्ति। तस्मिन् परतः तस्मिन् तद्धिते परतः अचामादेः अचः स्थाने उपगु इत्यत्र आदौ विद्यमानस्य उकारस्य स्थाने वृद्धिर्भवति। उकारस्य वृद्धिः इत्युक्ते औकारः। तो औपगु अ इति भवति। औपगु अ इति स्थितिः। अस्य औपगु इत्यस्य भसंज्ञा अस्ति वा? अजादिः भसंज्ञा अस्ति। पुनः भसंज्ञाधिकारं गच्छन्तु। भस्य इति सूत्रस्य अधिकारं गच्छन्तु। षष्ठाध्यायस्य चतुर्थे पादे षष्ठाध्यायस्य चतुर्थे पादे भस्य इति एकं सूत्रं वर्तते। लब्धं वा? भस्य 129। तस्मात् सूत्रात् अनन्तरं ओर्गुणः इति सूत्रं वर्तते। ओर्गुणः इति सूत्रं तस्मिन्नेव प्रकरणे अग्रे पश्यन्तु। ओर्गुणः इति सूत्रं लभते। 146 ओर्गुणः। ओर्गुणः। ओहो इति को अर्थः? ओहो उ इत्यस्य षष्ठी विभक्तिः। ओहो। करेक्ट। गुरुः गुरोः। गुरु उकारान्तं पदं तस्य षष्ठी विभक्ति गुरोः इति यथा भवति एवं उ इत्यस्य ओहो इति षष्ठी विभक्ति। ओहो गुणः भवति। कस्य ओहो गुणः भवति? भसंज्ञकस्य ओहो गुणः भवति। भसंज्ञकस्य कुत्र विद्यमानस्य ओहो गुणः भवति? अन्ते विद्यमानस्य अलोन्ते। भसंज्ञकस्य अन्ते विद्यमानस्य उवर्णस्य गुणः भवति। इदानीम् औपगु इति अस्ति वा? औपगु प्लस् अ इति स्थितिः। इदानीम् औपगु गकारोत्तरः उकारः अन्ते वर्तते। सम्पूर्णस्य भ इति संज्ञा अपि अस्ति। उकारोऽपि वर्तते। अन्ते विद्यमानस्य भसंज्ञकस्य अङ्गस्य किं भवति? वर्णान्तस्य गुणः भवति। उ इत्यस्य गुणः इत्युक्ते ओकारः। औपगो अ। औपगो अ। तदनन्तरम् अवादेशः औपगव अ औपगवः। अवगतं वा? इदानीम् आदौ तावत् अश्वलस्य अपत्यम् आश्वलायनः। तदनन्तरम् ऐदिकायनः इत्यत्र इकारस्य उदाहरणं प्रदर्शितम्। औपगवः इति उकारस्य यदि वृद्धिर्भवति तर्हि कथं भवति इति औपगवः औपमन्यवः इति एतत् सर्वं
आकारस्य ऐकारस्य औकारस्य च उदाहरणं प्रदर्शितम्। अवगतं वा? अवगतम्। आश्वलायनः इत्यत्र अकारस्य यदा वृद्धिर्भवति तर्हि आकारः जायते। ऐदिकायनः इत्यत्र इदिकस्य अपत्यम् इकारस्य स्थाने यदि वृद्धिर्भवति तर्हि ऐकारः। औपगवः उकारस्य स्थाने यदि वृद्धिर्भवति तर्हि औकारः। आ ऐ औ इति त्रयाणामपि उदाहरणं प्रदर्शितम्। अवगतं वा? एते सर्वे तत्र तद्भाविताः। वृद्धिर्भवति इति कृत्वा अकारः आकाररूपम् आयाति, इकारः इकारम्, उकारश्च औकारं स्वीकरोति खलु। तद्भाविता। वृद्धिर्भवति इत्युक्त्वा तत्र वृद्धिः जायते। वृद्धिर्भवति इति वचनात् वृद्धिः अत्र। अतः एते सर्वे आ ऐ औ सर्वे तद्भाविताः खलु। इदानीम् अतद्भावितानाम् उदाहरणं प्रदर्शयति। शालीयः मालीयः इति। वृद्धिसंज्ञा एतादृशाणां तु संज्ञया भावितानाम् एव आकार ईकार औकाराणां वृद्धिसंज्ञां करोति वा, अथवा स्वसंज्ञया ये न भाविताः सहजरूपेण ये स्थिताः तेषामपि आकार ईकार औकाराणां वृद्धिसंज्ञां विधास्यति वा इति चेत् सामान्येन सर्वेषां तद्भावितानाम् अतद्भावितानाम् इति सूत्रम् अर्थापितम्। इदानीं सामान्येन विहितस्य आकारः अथवा प्रकृत्या स्थितस्य आकारस्य वृद्धिसंज्ञायां सत्यां किं प्रयोजनम्? शालीयः मालीयः इति प्रयोजनम्। इदानीं शाला इति पदं शालायां भवः इत्यस्मिन् अर्थे शालीयः, मालायां भवः मालीयः। इदानीम् एकं पुष्पं वर्तते, तत् पुष्पं मालायाम् अस्ति। अन्यत् पुष्पं तत्रैव अस्ति पूजार्थं स्थापितं, तत् स्थालिका मध्ये तत्र तथैव नाम माला मध्ये नास्ति, त्रोटितं वर्तते। एकं पुष्पं मालीयं पुष्पम्, अपरं पुष्पम् अमालीयं पुष्पम् इति वक्तुं शक्यते वा? हाँ, एक फूल जो है एक माला में चढ़ा हुआ है, दूसरा जो है वैसे ही थाली में रखा हुआ है। तो एक फूल को हम मालीयम पुष्पम कह सकते हैं, जो माला में है, मालायाम भवम पुष्पम मालीयम पुष्पम। जो माला में नहीं है उसको हम अमालीयम पुष्पम कह सकते हैं, है ना। वैसे शालायां भवः, अयं छात्रः शालायां भवः, अयं च छात्रः शालायां न भवः। यः शाला मध्ये नास्ति, इदानीं यथा सर्वे आन्लैन् मध्ये पठन्तः सन्ति एवं सर्वे अशालीयाः छात्राः वयं। ये च शालां गत्वा पठन्ति ते शालीयाः छात्राः। ये च छात्राः शालां न गच्छन्ति तथापि छात्राः, ते अशालीयाः छात्राः। एवं च शाला इति पदं वर्तते। अत्र आदौ कः वर्णः वर्तते? शाला इत्यस्मिन् पदे कः वर्णः आदौ? अच् मध्ये कति अच् वर्णाः सन्ति अत्र? द्वे। तत्र आदौ कः अच् अस्ति? अचां मध्ये शकारयुक्त शकारोत्तरः आकारः। हाँ, शकारोत्तर आकार। हाँ, सः आदिमः अच्। इदानीं प्रथमाध्यायस्य प्रथमपादस्य चरमात् पूर्वतमं सूत्रं किं? वृद्धिर्यस्याचामादिस्तद्वृद्धं यदादीनित एङ् प्राजां देशे इति एवं क्रमः। वृद्धिर्यस्य अचामादिः तद्वृद्धम् इति सूत्रं श्रुतं स्यात् सर्वैः। यस्य अचाम् आदिः वृद्धिः, यस्य शब्दस्य अचाम् आदिः वृद्धिः तत्पदं तत्समुदायं किं भवति? वृद्धम् इति भवति। यस्य अचाम् आदिः वृद्धिः तत्पदं वृद्धसंज्ञकं भवति। इदानीं शाला इति पदं यदस्ति तत्र आदौ अचां मध्ये आदिः अच आकारः वर्तते।
अस्य आकारस्य वृद्धिः इति संज्ञा अस्ति वा न वा? अस्ति अस्ति। कथम्? अस्ति अतद्भावितानामपि वृद्धिसंज्ञा अस्ति इति सूत्रार्थत्वात्। आम् वृद्धिसंज्ञा तद्भावितानामपि अस्ति, अतद्भावितानामपि अस्ति। वृद्धि इति शब्दमुच्चार्य अत्र आकारः नागतः, स्वाभाविकः अत्र आकारः। तादृशस्यापि आकारस्य वृद्धिसंज्ञा अस्ति। एवं च शाला इत्यत्र आकारः वृद्धिसंज्ञकः, अतः शाला इति सम्पूर्णं पदं वृद्धसंज्ञकं पदम्। तस्मात् वृद्धसंज्ञकात् प्रातिपदिकात् भवः इत्यस्मिन् अर्थे किं भवति? उच्यमानाः प्रत्ययाः भवन्ति। तत्र भवः इति एकं सूत्रं वर्तते। तत्र भवः इति एकं सूत्रं। तत्र भवः इत्यस्य को अर्थः? तत्र इत्युक्ते सप्तमी समर्थात् प्रातिपदिकात् भवः इत्यस्मिन् अर्थे प्रत्ययाः भवन्ति। तस्मिन् अधिकारे वृद्धाच्छः इति एकं सूत्रं वर्तते। वृद्धात् छः इति। वृद्धात् प्रातिपदिकात् सप्तमी समर्थात् किं भवति? भवः इत्यस्मिन् अर्थे छ इति प्रत्ययो भवति। सप्तमी समर्थः इत्युक्ते शालायाम् इति सप्तमी समर्थं प्रातिपदिकम्। इदं च प्रातिपदिकं कीदृशं? वृद्धसंज्ञकं प्रातिपदिकं शाला। वृद्धसंज्ञकात् सप्तमी समर्थात् प्रातिपदिकात् छ इति प्रत्ययः भवति। शाला ङि भवसु इति स्थिते प्रथमा समर्थात् शालाङि इति शब्दात् किं भवति? छ प्रत्ययः भवति। छ प्रत्यये कृते तत्सर्वं सुपो धातु प्रातिपदिको सर्वं भवति। तदनन्तरम् आयनेयीनीयः इति सूत्रात् छकारस्य ईय इति आदेशः भवति। शाला छ इति स्थिते छकारस्य ईय इति आदेशः भवति। ईय इति आदेशः। इदानीं शाला इति आकारः ईय इति तद्धितः। यस्येति च पुनः आकारस्य ईकारे परे लोपः। अत्र उदाहरणम् आगतं वा? सार्थकता यस्येति च। नो चेत् अत्र सवर्णदीर्घः नास्ति, अत्र किमपि अन्यत् स्यात्। अतः ईकारे परे आकारस्य लोपः। शाल ईय शालीयः एवं मालीयः। अवगतं वा? अवगतम्। तो एवं च तद्भावितानाम् अतद्भावितानां सामान्येन आकार इकार उकाराणां किं भवति? वृद्धिसंज्ञा भवति। एतत् सर्वं सूत्रस्य विषयः। वृद्धिरादेश इति सूत्रस्य विषयः। इदानीं वृद्धिः इति संज्ञा विधीयते। वृद्धेः विधानं कुत्र कुत्र अस्ति? वृद्धिः इति संज्ञा इदानीं विधीयते। संज्ञाकरणस्य किं प्रयोजनं? तस्य विधानं कुर्यात्। कुत्र कुत्र वृद्धिः इति शब्दमुच्चार्य वृद्धिविधानं करोति सूत्रकारः? वृद्धिप्रदेशाः कुत्र कुत्र सन्ति? सिचिवृद्धिः परस्मैपदेषु। सप्तमाध्यायस्य द्वितीयपादस्य आदिमं सूत्रम्। अष्टाध्यायी मध्ये पश्यन्तु, एकवारं मार्क् अपि कर्तुं शक्यते। 7 to 1। ततः आरभ्य तत्र इड्विधानं कृतं, नेड् वशीकृति इति। अस्ति वा? नेड् वशीकृति इति लब्धं वा? नेड् वशीकृति इति सूत्रं 7 to 8। तत्पर्यन्तं तत्सूत्रपर्यन्तं किमस्ति? वृद्धिप्रकरणं। वृद्धिर्भवति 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 इति तेषां सर्वेषां सूत्राणाम् अर्थः। अवगतं वा? अवगतम्। तो यहाँ पर आपको वृद्धि यानी लुङ् लकारं, मुख्यतः अत्र लुङ् लकारस्य विषयः। लुङ् लकारे कुत्र कुत्र वृद्धिर्भवति, कुत्र कुत्र वृद्धिर्न भवति? परस्मैपदे वृद्धिर्भवति। अचैषीत्, अनैषीत्, अलावीत्, अपाठीत् इति। तत्र वृद्धिः कुत्र भवति कुत्र न भवति इति सर्वं तत्र अत्र चर्चितम् अस्ति। सिचिवृद्धिः परस्मैपदेषु इति। तदनन्तरं
मृजेर्वृद्धिः अस्यैव पादस्य अन्ते, द्वितीयपादस्य सप्तमाध्यायस्य द्वितीयपादस्य अन्ते मृजेर्वृद्धिः इति सूत्रं लब्धं वा? 114। ततः आरभ्य इदं विशिष्टं वर्तते। ततः आरभ्य तृतीयपादस्य कुत्रपर्यन्तं नातः परस्य वाहनस्य ढे तत्प्रत्यस्य च एकं कुत्रपर्यन्तमस्ति 35 जनिवध्योश्च तत्र अर्तिश्रीव्ली रीक्ष्मायातां पुग्नौ इति सूत्रं वर्तते। तृतीयपादस्य 36 7335 पर्यन्तं वृद्धिप्रकरणं। मृजेर्वृद्धिः इति आरभ्य तत्सूत्रादारभ्य मृजेर्वृद्धिः इति सूत्रादारभ्य तस्य अनन्तरस्य पादस्य 35 सूत्रपर्यन्तं वृद्धिप्रकरणं। वृद्धिर्भवति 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 अयमेव अर्थः। एषु सर्वेषु सूत्रेषु वृद्धिविधानं प्रधानम्। पूर्वपदस्य वृद्धिर्भवति, पूर्वपदस्य वृद्धिर्भवति, उत्तरपदस्य वृद्धिर्भवति, उभयपदस्य वृद्धिर्भवति, अस्मिन् पदे पूर्वपदस्य न भवति, उत्तरपदस्यैव भवति, एवमेवं सर्वं तत्र चर्चितं वर्तते। अवगतं वा? अन्यदपि वर्तते कुत्र? वृद्धिरेचि इति। वृद्धिरेचि एतेधत्युत्सु तत्रापि वृद्धिप्रकरणम् उक्तं किञ्चित्, तत्र बहु नास्ति, सूत्राणि अल्पानि सन्ति। एवं वृद्धिसंज्ञाम् उच्चार्य क्वचित् क्वचित् कार्याणि करोति। एतत् प्रकरणं वर्तते। प्रकरणशः वृद्धिसंज्ञाम् उपयुङ्क्ते आचार्यः। वृद्धिसंज्ञाम् उपयुज्य वृद्धेः विधानं करोति। आकार इकार उकाराणां विधानं करोति। अवगतं वा? अवगतम्। सम्यक् अवगतम्। अत्र अंशाः के चर्चिताः? एतत् सूत्रं सम्पन्नम् इदानीम्। अस्मिन् सूत्रे पुनः एकं सिंहावलोकनं कुर्मः। इदं संज्ञासूत्रम् इति चर्चितम् आदौ। वृद्धिः इति संज्ञासूत्रं कथं कथम् इति सर्वं चर्चितं। तदनन्तरं का संज्ञा? वृद्धिः इति संज्ञा। आदैत् संज्ञिनः, आ इ औ इति वर्णाः संज्ञिनः। एवमेव समुदायस्य संज्ञा भवति वा प्रत्येकस्य भवति वा इति चेत् प्रत्येकं वर्णानाम् एकैकस्य वर्णस्य वृद्धिः संज्ञा भवति इति चर्चितं। तदनन्तरं तद्भावितानाम् अतद्भावितानाम् उभयेषामपि वृद्धिसंज्ञा क्रियते। तपरकरणं किमर्थं कृतम्? आकारस्य कृते कृतं वा ऐकार उकाराणां कृते ऐकार औकारयोः कृते कृतं वा? ऐदर्थम् ऐकार औकारयोरर्थं कृतं तपरकरणम्। एतत् सर्वं तदनन्तरम् उदाहरणानि सूत्रस्य एते अंशाः। अवगतं वा? अत्र अचर्चिताः अपि कच्चित् विषयाः सन्ति। तद् वृद्धिशब्दस्य आदौ उच्चारणं किमर्थं करोति, अनन्तरोच्चारणं कुर्यात् खलु इति एतत् सर्वं तत्र महाभाष्यादिषु एतत् चर्चा कृता वर्तते। तद् मया सङ्केतरूपेण कृतं वर्तते। वृद्धिशब्दस्य मङ्गलार्थम् आदौ उच्चारणं कृतम्। इदमस्माभिः न दृष्टम् अथवा न चर्चितम् आदौ। किं वृद्धिः भवेत्, छात्राणां वृद्धिर्भवेत्, छात्राणाम् आयुः आरोग्यादिकं सर्वं तेषां ये अत्र व्याकरणस्य अध्ययनं कुर्वन्ति तेषां मङ्गलाचरणं तेषां कृते मङ्गलम् आचरति सूत्रकारः। आदैच वृद्धिः इति अनुच्चार्य वृद्धिरादैच इति करोति। अतः एतत् मङ्गलार्थमिदम् इति कृत्वा मङ्गलादीनि मङ्गलमध्यानि मङ्गलान्तानि च शास्त्राणि प्रथन्ते इति महाभाष्ये वाक्यं वर्तते। यत् शास्त्रम् अथवा योऽयं ग्रन्थः यत्र मङ्गलम् आदौ उच्चारयन्ति, मङ्गलं च मध्ये उच्चारयन्ति, मङ्गलं च अन्ते उच्चारयन्ति, तत् शास्त्राणि प्रथन्ते। तस्य प्रचारः प्रसारः इत्यादिकं भवति। तेषाम् अध्येतारश्च वीरपुरुषकाः भवन्ति, आयुष्मत्पुरुषकाराः च भवन्ति इति एतत् सर्वं चर्चितम्। अत्र नास्ति, अस्मिन् वृत्तिग्रन्थे नास्ति, अन्यत्र चर्चिताः भवन्ति। एवमेव वृद्धिरादैच् इति चकारः श्रूयते। वस्तुतः किं स्यात्? चकारान्तं पदं कुत्रापि न श्रूयते। उदाहरणार्थं वाच् इति पदं, तस्य प्रथमाविभक्तौ किं रूपं? वाक् इति। वाचोः कुः इति कुत्वं भवति सर्वत्र। अत्र तथा न कृतम्।
वृद्धिरादै इति न वावसाने कृतं। वावसाने इति नास्ति, अत्र वृद्धिरा अस्ति चोः कुः इति कुत्वं किमर्थं नास्ति इति, चोः कुः इति पदान्ते कुत्वं करोति सर्वत्र, कुत्वं सर्वत्र भवति, अत्र किमर्थं न अनुसृतं कुत्वं, वृद्धिरादैक् इति किमर्थं न कृतम् इति तत्र पदस्य कुत्वं किमर्थं नास्ति इति प्रश्नः क्रियते। तद् कुत्वं कुत्र भवति, पदस्य अन्ते विद्यमानस्य च वर्गस्य कवर्गादेशः भवति, इदं पदमेव नास्ति इति उच्चारयन्ति। यतिभम् अयस्म्यादीनि छन्दसि इति सूत्रं वर्तते। अयस्म्यादीनि अयोमयानि इति भवेत्, अयोमयम् इति भवेत्, अयस्मयम् इति भवति। सकारस्य ऋत्वविसर्गादयः न भवन्ति, कुतः, पदत्वाभावात् इति उच्चार्यन्ते। अयस्मया इति वेदे अस्ति पदम्। अयस्म्यादीनि छन्दसि किं भवति, यस्य पदसंज्ञा अस्ति तस्य भसंज्ञा नास्ति, यस्य भसंज्ञा अस्ति तस्य पदसंज्ञा नास्ति इति आकडारादेका संज्ञा इति सूत्रस्य नियमः। तदा यदा भवति तद् चर्चितं भवति, परन्तु एतत् पश्यन्तु, एतत् सूत्रं यदस्ति वृद्धिरादेच् इति सूत्रम्, एतत् छन्दोवत् भवति, इदं वेदवत् अस्य परिगणनं कर्तव्यम् इति ज्ञापयितुं सूत्रकारः किं करोति, वृद्धिरादैच् इति कुत्वम् अकृत्वा पठति। इदं शास्त्रं वृद्धिरादैच् इति व्याकरणशास्त्रम् इदानीं प्रवर्तते, इदं शास्त्रं छन्दोवत् भवति, अस्य स्थानं छन्दसां समानं वर्तते इति ज्ञापयितुं सूचितुं च सूत्रकारः कुत्वम् अकृत्वा, यथा छन्दसि यथा वेदे कुत्वादिकं न भवति, कुत्वस्य प्राप्तिसत्यामपि यथा तथा न करोति तत्र वेदेषु, एवमेव अत्रापि क्वचित् एवं निर्देशः भवति। तेन किं ज्ञापयति इति चेत् इदं शास्त्रं छन्दोवत् भवति, वेदस्य यत् स्थानं तादृशं स्थानम् अस्यापि शास्त्रस्य इति सूचितम्। अवगतं वा? एतत् सर्वम् अस्मिन् वृत्तिग्रन्थे नोक्तम्। इयं चर्चा तत्र वृत्तिग्रन्थे न चर्चिता, परन्तु अन्यत्र महाभाष्यादिषु अन्यत्र वृत्तिग्रन्थेषु अथवा अन्यत्र शास्त्रेषु चर्चिताः सन्ति। अस्तु, समापयामः। धन्यवादः महोदय। गुणः इति सूत्रं। धन्यवादः। ये प्रष्टव्यं किमपि अस्ति चेत् कृपया यदा यदा समयः प्राप्यते पुनः पृच्छताम्। आं महोदय, धन्यवादः। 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 राम